ॐ श्री सरस्वत्यै नमः। अथ श्री सरस्वतीस्तोत्रम्। या कुन्देन्दुतुषारहारधवलां या शुभ्रवस्त्रावृतां या वीणावरदण्डमण्डितकरां या श्वेतपद्मासनां या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दितां सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। आशासुराशे भवदङ्गवल्ली भासैव दासे कृतदुग्धसिन्धुं मन्दस्मितैर्निन्दितशारदेन्दुं वन्दे रविन्दासन सुन्दरि त्वां वन्दे रविन्दासन सुन्दरि त्वां। शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। सरस्वतीं च तां नौमीं वागधिष्ठातृदेवतां देवत्वं प्रतिपद्यन्ते यदनुग्रहतो जनाः। पातु नो निकषग्रावा मतिहेम्नः सरस्वती प्राज्ञेतरपरिच्छेदं वचसैव करोति या। शुक्लां ब्रह्मविचारसारपरमामाद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां च दधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। वीणाधरे विपुलमङ्गलदानशीले भक्तार्थिनाशिनि विरिञ्चि हरीशवन्द्ये कीर्तिप्रदेऽखिलमनोरथदे महार्हे विद्याप्रदायिनि सरस्वति नौमि नित्यं विद्याप्रदायिनि सरस्वति नौमि नित्यं। श्वेताब्जपूर्णविमलासन संस्थितेः श्वेताम्बरावृतमनोहर मञ्जुगात्रे उद्यन्मनोज्ञसितपङ्कज मञ्जुलास्ये विद्याप्रदायिनि सरस्वति नौमि नित्यं विद्याप्रदायिनि सरस्वति नौमि नित्यं। मातस्त्वदीयपदपङ्कज भक्तियुक्ता ये त्वां भजन्ति निखिलान् परान् विहाय ते निर्जरत्वमिह यान्ति कलेवरेण भुवन्हि वायुगगनाम्बुविनिर्मितेन भुवन्हि वायुगगनाम्बुविनिर्मितेन। मोहान्धकारभरिते हृदये मदीये मातः सदैव कुरु वासमुदारभावे स्वीयाखिलावयवनिर्मल सुप्रभाभिः शीघ्रं विनाशय मनोगतमन्धकारं शीघ्रं विनाशय मनोगतमन्धकारम्। ब्रह्मा जगत्सृजति पालयति इन्दिरेशः शम्भुर्विनाशयति देवि तव प्रभावैः न स्यात् कृपा यदि तव प्रकटप्रभावे न स्यु कथञ्चिदपि ते निजकार्यदक्षाः न स्यु कथञ्चिदपि ते निजकार्यदक्षाः। लक्ष्मीर्मेधाधरा पुष्टिर्गौरी तुष्टिः प्रभाधृतिः। एताभिः पाहि तनुभिरष्टाभिर्मां सरस्वतीं। सरस्वत्यै नमो नित्यं भद्रकाल्यै नमो नमः। वेदवेदान्तवेदाङ्ग विद्यास्थानेभ्य एव च। सरस्वती महाभागे विद्ये कमललोचने। विद्यारूपे विशालाक्षि विद्यां देहि नमोऽस्तु ते। यदक्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। इति श्रीं सरस्वती स्तोत्रं सम्पूर्णम्।